श्रीबटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धरणबटुकभैरवप्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धरणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धरणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः कङ्कालकालशमना कालाकाष्ठातनः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः अभिरूभैरवीनाथो भूतपो योगिनिः पतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कृपालभृत कालकपालिमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलनेत्रश्च शिखिं मेयः त्रिलोकभृत त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षपतुरभिक्षोभ परिचाचः परिकरः धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः प्रशान्तशान्तिदः शुद्ध शङ्कप्रियरबान्धवः अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तशिखी सखः भूधरो भूधराधीशो भूतिर्भूतारतात्मजः कपालधारी मुण्डिश्च नागयज्ञोपवीतवान् ब्रह्मणो मोहनोस्तम्भी मारणाक्षोभणोस्तथा शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः बलिभोगी भुवन्नाथो बालबालो पराक्रमः सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः कामी कलिनिधिकान्त कामिनी वशकान्तवृत जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः कथन्ते कथितं देवी रहस्यं सर्वकामदं य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्रीबटुकभैरवाय नमः। श्रीबटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धरणबटुकभैरवप्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः कङ्कालकालशमना कालाकाष्ठातनः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः अभिरूभैरवीनाथो भूतपो योगनिःपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कृपालभृत कालकपालिमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलनेत्रश्च शिखिं मेयः त्रिलोकभृत त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षपतुरभिक्षोभ परिचाचः परिकरः धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः प्रशान्तशान्तिदः शुद्ध शङ्कप्रियरबान्धवः अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तशिखी सखः भूधरो भूधराधीशो भूतिर्भूतारतात्मजः कपालधारी मुण्डिश्च नागयज्ञोपवीतवान् ब्रह्मणो मोहनोस्तम्भी मारणाक्षोभणोस्तथा शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः बलिभोगी भुवन्नाथो बालबालो पराक्रमः सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः कामी कलिनिधिकान्त कामिनी वशकान्तवृत जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः कथन्ते कथितं देवी रहस्यं सर्वकामदं य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद आपदुद्धरणबटुकभैरव प्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद आपदुद्धरणबटुकभैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद आपदुद्धरणबटुकभैरव प्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च। भूतात्मा भूतभावनः। क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। स्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत। रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमन कालाकाष्ठातनः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरभिनाथो भूतपो योगनिःपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रोज्ज्वलनेत्रश्च शिखिमेयः त्रिलोकभृत। त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुर्भिक्षोभ परिचाचः परिकरः। धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदः शुद्ध शङ्कप्रियरबान्धवः। अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान्। जृम्भनो मोहनो स्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः। बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत। जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं। न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा। न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये। बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः। सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत। रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमन कालाकाष्ठातनः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरभिनाथो भूतपो योगनिःपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रोज्ज्वलनेत्रश्च शिखिं मेयः त्रिलोकभृत। त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुर्भिक्षोभ परिचाचः परिकरः। धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदः शुद्ध शङ्कप्रियरबान्धवः। अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान्। जृम्भनो मोहनो स्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः। बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत। जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं। न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा। न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये। बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः। सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत। रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमना कालाकाष्ठातनः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरभिनाथो भूतपो योगनिःपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रोज्ज्वलनेत्रश्च शिखिं मे यत्त्रिलोकभृत। त्रिमूर्ति ताम्रडुम्बश्च शान्ता जनप्रिया बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुर्भिक्षोभ परिचाचः परिकरः धूर्तो दिगम्बरशौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदशुद्ध शङ्कप्रियरबान्धवः अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तशिखी सखः भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान् जृम्भनो मोहनोस्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये। बन्धने च महाघोरे पठे स्तोत्रनिमग्भिः। सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमदापदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमना कालाकाष्ठातनः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरवीनाथो भूतपो योगनिःपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रोज्ज्वलनेत्रश्च शिखिं मे यत्त्रिलोकभृत। त्रिमूर्ति ताम्रडुम्बश्च शान्ता जनप्रिया बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुर्भिक्षोभ परिचाचः परिकरः धूर्तो दिगम्बरशौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदशुद्ध शङ्कप्रियरबान्धवः। अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तशिखी सखः। भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान्। जृम्भनो मोहनो स्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः। बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत। जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं। न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा। न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये। बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः। सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद आपदुद्धरणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमदापदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। श्मशानवासी मांसांसि खर्पराशि स्मरान्तकृत। रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमन कालाकाष्ठातनः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरवीनाथो भूतपो योगनिःपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रोज्ज्वलनेत्रश्च शिखिं मे यत्त्रिलोकभृत। त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुर्भिक्षोभ परिचाचः परिकरः। धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदशुद्ध शङ्कप्रियरबान्धवः। अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तशिखी सखः। भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान्। जृम्भनो मोहनो स्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः। बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत। जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं। न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा। न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये। बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः। सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत। रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमन कालाकाष्ठातनः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरवीनाथो भूतपो योगिनिः पतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलनेत्रश्च शिखिं मेयः त्रिलोकभृत। त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुर्भिक्षोभ परिचाचः परिकरः। धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदः शुद्ध शङ्कप्रियरबान्धवः। अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तशिखी सखः। भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान्। जृम्भनो मोहनो स्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः। बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत। जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं। न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा। न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये। बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः। सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः। श्री बटुकभैरवाय नमः। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमदापद्धरणभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये समर्पयामि नमः। रं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धरणबटुकभैरव प्रीतये नमो नमः। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रस्य क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट। स्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत रक्तापपानपसिद्ध सिद्धिद सिद्धिसेवितः। कङ्कालकालशमना कालाकाष्ठातनः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः। अभिरूभैरवीनाथो भूतपो योगिनिः पतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कृपालभृत। कालकपालिमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलनेत्रश्च शिखिं मेयः त्रिलोकभृत। त्रिमूर्ति ताम्रडम्बश्च शान्ता जनप्रिया। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षपतुरभिक्षोभ परिचाचः परिकरः। धूर्तो दिगम्बरः शौरिर्हरिणपाण्डुलोचनः। प्रशान्तशान्तिदः शुद्ध शङ्कप्रियरबान्धवः। अष्टमूर्तिर्निदेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधार षडाधार सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूतिर्भूतारतात्मजः। कपालधारी मुण्डिश्च नागयज्ञोपवीतवान्। जृम्भनो मोहनोस्तम्भी मारणाक्षोभणोस्तथा। शुद्धनीलाञ्जनप्रख्य देहमण्डूविभूषणः। बलिभोगी भुवन्नाथो बालबालो पराक्रमः। सर्वापदस्तारुणो दुर्गो दुष्टभूतनिषेवितः। कामी कलिनिधिकान्त कामिनी वशकान्तवृत। जगतरक्षाङ्करो तन्तो मायामन्त्रौषधीमयः। सर्वसिद्धिप्रदो वैद्य प्रभविष्णुरितिभिः। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। कथन्ते कथितं देवी रहस्यं सर्वकामदं। य इदं पठिते स्तोत्रं नाम्नाष्टशतमुत्तमं। न तस्यं दुष्कृतं किञ्चित् च भूतं भयं तथा। न शत्रवो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पापेभ्यो भयं नैव पठे स्तोत्रमतिशुधिः। मारीभयराजभये तथा चोरग्निभये औपदात्कालिभये चैव तथा दुःस्वप्नवे भये बन्धने च महाघोरे पठे स्तोत्रनिमग्धिः सर्वं प्रशमनयान्ति भयं भैरम्बकीर्तनात्। ॐ श्री बटुकभैरवाय नमः।